अथ 32 सर्गः। नर्मदा पुलिने यत्र राक्षसेन्द्रः सदारुणः पुष्पोपहारं कुरुते तस्माद्देशाददूरतः। अर्जुनो जयतां श्रेष्ठो माहिष्मत्याः पतिः प्रभुः क्रीडते सह नारीभिर्नर्मदा तोयमाश्रितः। तासां मध्ये गतो राजा रराज च तदार्जुनः करेणूनां सहस्रस्य मध्यस्थ इव कुञ्जरः। जिज्ञासुः स तु बाहूनां सहस्रस्योत्तमं बलम् रुरोध नर्मदा वेगं बाहुभिर्बहुभिर्वृतः। कार्तिवीर्यभुजासक्तं तज्जलं प्राप्य निर्मलं कूलोपहारं कुर्वाणं प्रतिश्रोतः प्रधावति। समीननक्रमकरः स पुष्पकुशसंस्तरः स नर्मदाम्भसो वेगः प्रावृट्काल इवा बभौ। स वेगः कार्तिवीर्येण सम्प्रेषित इवाम्भसः पुष्पोपहारं सकलं रावणस्य जहारः। रावणोर्धसमाप्तं तत् मुत्सृज्य नियमं तदा नर्मदां पश्यते कान्तां प्रतिकूलां यथा प्रियाम्। पश्चिमेन तु तं दृष्ट्वा सागरोद्गारसन्निभं वर्धन्तमम्भसो वेगं पूर्वमाशां प्रविश्यतु। ततोऽनुद्भ्रान्तशकुनां स्वभावे परमे स्थितां निर्विकाराङ्गनाभासाद्मपश्यद् रावणो नदीम्। सभ्येतरकराङ्गुल्या यशब्दास्योदशाननः वेगप्रभवमन्वेष्टुं सोदिशच्छुकशारणौ। तौ तु रावणसन्दिष्टौ भ्रातरौ शुकसारणौ व्योमान्तर्गतौ वीरौ प्रस्थितौ पश्चिमामुखौ। अर्धयोजनमात्रं तु गत्वा तौ रजनीचरौ पश्येतां पुरुषं तोये क्रीडन्तं सहयोषितम्। बृहत्सालप्रतीकाशं तोयव्याकुलमूर्धजं मदरक्तान्तनयनं मदव्याकुलचेतसम्। नदीं बाहुसहस्रेण रुन्धन्तमरिमर्दनं गिरिं पादसहस्रेण रुन्धन्तमिव मेदिनीम्। बालानां वरनारीणां सहस्रेण समावृतं समदानां करेणूनां सहस्रेणेव कुञ्जरम्। तमद्भुततरं दृष्ट्वा राक्षसौ शुकसारणौ सन्निवृत्तावुपागम्य रावणं तमथोचतुः। बृहत्सालप्रतीकाशः कोऽप्यसौ राक्षसेश्वर नर्मदां रोधवत् रुद्ध्वा क्रीडापयति योषितः। तेन बाहुसहस्रेण सन्निरुद्धजला नदी सागरोद्गारसङ्काशानुद्गारान् सृजते मुहुः। इत्येवं भाषमाणौ तौ निशम्य शुकसारणौ रावणोऽर्जुन इत्युक्त्वा स ययौ युद्धलालसः। अर्जुनाभिमुखे तस्मिन् रावणे राक्षसाधिपे
चण्डः प्रवाति पवनः सनादः सरजस्तथा सकृदेव कृतो रावः संरक्तपृषतो घनैः महोदर महापार्श्व धूम्राक्षशुकसारणैः संवृतो राक्षसेन्द्रस्तु तत्रागादि यत्र चार्जुनः अदीर्घेणैव कालेन स तदा राक्षसो बली तं नर्मदाहिदं भीम मा जगामाञ्जनप्रभः स तत्र स्त्री परिवृतं वासिताभिरिव द्वीपम् नरेन्द्रं पश्यते राजा राक्षसानां तदार्जुनम् स्वरोषाद्रक्तनयनो राक्षसेन्द्रो बलोद्धतः इत्येवमर्जुनामात्यानाह गम्भीरया गिरा अमात्याः क्षिप्रमाख्यात हैहयस्य नृपस्य वै युद्धार्थं समनुप्राप्तो रावणो नाम नामतः रावणस्य वच श्रुत्वा मन्त्रिणोऽथार्जुनस्य ते उत्तस्थुः सायुधास्तं च रावणं वाक्यमब्रुवन् युद्धस्य कालो विज्ञातः साधु भो साधु रावण यः क्षीबं स्त्रीगतं चैव योद्धुमुत्सहसे नृपम् स्त्रीसमक्षगतं यत्त्वं योद्धुमुत्सहसे नृप वासिता मध्यगं मत्तं शार्दूल इव कुञ्जरम् क्षमस्वाद्य दशग्रीव पुष्यतां रजनी त्वया युद्धे श्रद्धा तु यद्यस्ति श्वस्तात समरेऽर्जुनम् यदि वापि त्वरा तुभ्यं युद्धतृष्णा समावृत निपात्यास्मान् रणे युद्ध मर्जुनेनोपयास्यसि ततस्तैरावणामात्यै रमात्यास्ते नृपस्यतु शोदिताश्चापि ते युद्धे भक्षिताश्च बुभुक्षितैः ततो हलहला शब्दो नर्मदातीरगो बभो अर्जुनस्यानुयात्राणां रावणस्य च मन्त्रिणाम् इषुभिस्तोमरैः प्रासैस्त्रिशूलैर्वज्रकर्षणैः स रावणानर्दयन्तः समन्तात् समभिद्रुताः हैहयाधिपयोधानां वेगासीत् सुदारुणः स न क्रमेण मकर समुद्रस्येव निःश्वनः रावणस्य तु दैमात्याः प्रहस्तशुकसारणाः कार्तवीर्यबलं क्रुद्धा निहन्ति स्म स्वतेजसा अर्जुनाय तु तत्कर्म रावणस्य समन्त्रिणः क्रीडमानाय कथितं पुरुषैर्भयविह्वलैः श्रुत्वा नाभेतव्यमिति स्त्रीजनं स तदार्जुनः उत्ततार जलात् तस्मात् गङ्गातोयादिवाञ्जनः क्रोधदूषितनेत्रस्तु स तदार्जुन पावकः प्रज्ज्वाल महाघोरो युगान्त इव पावकः स तूर्णतरमादाय बरहेमाङ्गदो गदाम् अभिरुद्रावरक्षांसि तमांसीव दिवाकरः बाहुविक्षेपकर्णाम् समुद्यम्य महागदाम्
गारुडं वेगमास्थाय आपपातैव सोऽर्जुनः। तस्य मार्गं समारुध्य विन्ध्योर्कस्यैव पर्वतः स्थितो विन्ध्य इवाकम्प्यः प्रहस्तो मुसलायुधः। ततोऽस्य मुसलं घोरं लोहबद्धं मदोद्धतः प्रहस्तः प्रेषयन् क्रुद्धो ररास च यथान्तकः। तस्याग्रे मुसलस्याग्नि रशोकापीडसन्निभः प्रहस्तकरमुक्तस्य बभूव प्रदहन्निव। आधावमानं मुसलं कार्तवीर्यस्तदार्जुनः निपुणं वञ्चयामास गदया गतविक्लवः। ततस्तमभिदुद्राव स गदो हैहयाधिपः भ्रामयाणो गदां गुर्भीं पञ्चबाहुशतोच्छ्रयाम्। ततो हतोऽतिवेगेन प्रहस्तो गदया तदा निपपातः स्थितः शैलो वज्रिवज्रहतो यथा। प्रहस्तं पतितं दृष्ट्वा मारीचशुकसारणाः समहोदरधूम्राक्षा अपसृष्टारणाजिरात्। अपक्रान्तेष्वमात्येषु प्रहस्ते च निपातिते रावणोऽभ्यद्रवत्तूर्णमर्जुनं नृपसत्तमम्। सहस्रबाहोस्तद्युद्धं विंशद्बाहोश्च दारुणम् नृपराक्षसयोस्तत्र आरब्धं रोमहर्षणम्। सागराविव संक्षुब्धौ चलमूलाविवाचलौ तेजोयुक्ताविवादित्यौ प्रदहन्ताविवानलौ। बलोद्धतौ यथा नागौ वसितार्थे यथा वृषौ मेघाविव विनर्दन्तौ सिंहाविव बलोत्कटौ। रुद्रकालाविव क्रुद्धौ तौ तदा राक्षसार्जुनौ परस्परं गदां गृह्य ताडयामास तुर्भृशम्। वज्रप्रहारानचला यथा घोरान् विषेहिरे गदाप्रहारांस्तौ तत्र सेहाते नरराक्षसौ। यथा शनिरवेभ्यस्तु जायतेऽथ प्रतिश्रुतिः तथा तयोर्गदापोतैर्दिशः सर्पाः प्रतिश्रुताः। अर्जुनस्य गदा साधु पात्यमाना हितोरसि काञ्चनाभं नभश्चक्रे विद्युत्सौदामनी यथा। तथैव रावणेनापि पात्यमाना मुहुर्मुहुः अर्जुनोरसि निर्भाति गदोल्केव महागिरौ। नार्जुनः खेदमायादि न राक्षसगणेश्वरः सममासीत्तयोर्युद्धं यथा पूर्वं बलीन्द्रयोः। शृङ्गैरिव वृषायुद्धं दन्ताग्रैरिव कुञ्जरौ परस्परं विनिघ्नन्तौ नरराक्षससत्तमौ। ततोऽर्जुनेन क्रुद्धेन सर्वप्राणेन सा गदा स्तनयोरन्तरे मुक्ता रावणस्य महोरसि। वरदानकृतत्राणे सा गदा रावणोरसि दुर्बलेव यथा वेगं द्विधा भूता पतत्क्षितौ। स त्वर्जुन प्रयुक्तेन गदाघातेन रावणः
अपासर्पद्धनुर्मात्रम् निशशाद च निष्टनन् सौबिह्वलम् तदालक्ष्य दशग्रीवम् ततोऽर्जुनः सहसोत्पत्य जग्राह गरुत्मानिव पन्नगम् स तु बाहुसहस्रेण बलात् गृह्य दशाननम् बबन्ध बलवान् राजा बलिं नारायणो यथा बध्यमाने दशग्रीवे सिद्धचारण देवताः साध्वीतिवादिनः पुष्पैः किरन्त्यर्जुनमूर्धनि व्याघ्रो मृगमिवादाय मृगराडिव कुञ्जरम् ररास हैहयो राजा हर्षादम्बुदवन्मुहुः प्रहस्तस्तु समाश्वस्तो दृष्ट्वा बद्धम् दशाननम् सहसा राक्षसः क्रुद्धो ह्यविदुद्राव हैहयम् नक्तम् चराणाम् वेगस्तु तेषामापतताम् बभौ उद्भूत आतपापाये पयोदानामिवाम्बुधौ मुञ्च मुञ्चेति भाषन्त स्तिष्ठ तिष्ठेति चासकृत् मुसलानि च शूलानि सोत्ससर्ज तदारणे अप्राप्तान्येव तान्याशु असम्भ्रान्तस्तदार्जुनः आयुधान्यमरारीणाम् जग्राहारि निषूदना ततस्तैरेव रक्षांसि दुर्धरैः प्रवरायुधैः भित्त्वा विद्रावयामास वायुरम्बुधरानिव राक्षसांस्त्रासयामास कार्तवीर्यार्जुनस्तदा रावणम् गृह्य नगरम् प्रविवेश सुहृद्भृतः सकीर्यमाणः कुसुमाक्षतोत्करैर्द्विजैः सपौरैः पुरुहूतसन्निभः ततोऽर्जुनः स्वाम् प्रविवेश ताम् पुरीम् बलिम् निगृह्येव सहस्रलोचनः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 32 सर्गः। अथ 33 सर्गः। रावणग्रहणम् तत्तु वायुग्रहणसन्निभम्। अथ 33 सर्गः। रावणग्रहणम् तत्तु वायुग्रहणसन्निभम्। ततः पुलस्त्यः शुश्राव कथितम् दिवि दैवतैः। ततः पुत्रकृतस्नेहात् कम्पमानो महाधृतिः माहिष्मतीपतिम् द्रष्टु मा जगाम महान् ऋषिः। स वायुमार्गमास्थाय वायुतुल्यगतिर्द्विजः पुरीम् माहिष्मतीम् प्राप्तो मनः सम्पात विक्रमः। सोमरावति संगाशाम् हृष्टपुष्टजनावृताम् प्रविवेश पुरीम् ब्रह्मा इन्द्रस्येवामरावतीम्। पादचारमिवादित्यम् निष्पतन्तम् सुदुर्दृशम्। ततस्ते प्रत्यभिज्ञाय अर्जुनाय न्यवेदयन्। पुलस्त्य इति विज्ञाय वचनाद्धैहयाधिपः शिरस्यञ्जलिमाधाय प्रत्युद्गच्छत्तपस्विनम्। पुरोहितोऽस्य गृह्यार्घ्यम् मधुपर्कम् तथैव च पुरस्तात् प्रययौ राज्ञः शक्रस्येव बृहस्पतिः।
ततस्तमृषिमायान्त मुद्यन्तमिव भास्करम् अर्जुनो दृश्य सम्भ्रान्तो बवन्देन्द्र इवेश्वरम् स तस्य मधुपर्कं गाम् पाद्यमर्घ्यं निवेद्य च पुलस्त्यमाह राजेन्द्रो हर्षगद्गदया गिरा अद्यैव मम रावत्या तुल्या माहिष्मते कृता अद्याहं तु द्विजेन्द्रत्वां यस्मात् पश्यामि दुर्दृशम् अद्य मे कुशलं देव अद्य मे कुशलं व्रतम् अद्य मे सफलं जन्म अद्य मे सफलं तपः यत्ते देवगणैर्वन्द्यौ वन्देऽहं चरणौ तव इदं राज्यमिमे पुत्रा इमे दारा इमे वयम् ब्रह्मन् किं कुर्मः किं कार्यमाज्ञापयतु नो भवान् तं धर्मेऽग्निषु पुत्रेषु शिव पृष्ट्वा च पार्थिवम् पुलस्त्योवाच राजानं हैहयानां तथार्जुनम् नरेन्द्राम्बुजपत्राक्ष पूर्णचन्द्रनिभानन अतुलं ते बलं येन दशग्रीवस्त्वया जितः भयाद्यस्योपतिष्ठेतां निष्पन्दौ सागरानिलौ सोऽयं मृधे त्वया बद्धः पौत्रो मे रणदुर्जयः पुत्रकस्य यशः पीतं नाम विश्रावितं त्वया मद्वाक्याद् वाच्यमानोऽद्य मुञ्च वत्स दशाननम् पुलस्त्याज्ञां प्रगृह्योचे न किञ्चन वचोऽर्जुनः मुमोच वै पार्थिवेन्द्रो राक्षसेन्द्रं प्रहृष्टवत् सतं प्रमुच्य त्रिदशारिमर्जुनः प्रपूज्य दिव्याभरणश्रगम्बरैः अहिंसकं सख्यमुपेत्य साग्निकम् प्रणम्य तं ब्रह्मसुतं गृहं ययौ पुलस्त्येनापि सन्त्यक्तो राक्षसेन्द्रः प्रतापवान् परिष्वक्तः कृतातिथ्यो लज्जमानो विनिर्जितः पितामहसुतश्चापि पुलस्त्यो मुनिपुङ्गवः मोचयित्वा दशग्रीवं ब्रह्मलोकं जगामः एवं स रावणः प्राप्तः कार्तवीर्यात् प्रदर्शनम् पुलस्त्यवचनाच्चापि पुनर्मुक्तो महाबलः एवं बलिभ्यो बलिनः सन्ति राघवनन्दन नावज्ञाहि परे कार्या यो इच्छेत् श्रेय आत्मनः ततः स राजा पिशिताशनानां सहस्रबाहोरुपलभ्य मैत्रीम् पुनर्नृपाणां कदनं चकार सर्वां पृथिवीं च दर्पात् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे त्रयस्त्रिंशः सर्गः। अथ चतुस्त्रिंशः सर्गः। अर्जुनेन विमुक्तस्तु रावणो राक्षसाधिपः चचार पृथिवीं सर्वा मनिर्विण्णस्तथा कृतः। राक्षसं वा मनुष्यं वा शृणुतेयं बलाधिकम् रावणस्तं समासाद्य युद्धे उभयति दर्पितः।
ततः कदाचित् किष्किन्धां नगरीं बालिपालिताम् गत्वा उहयति युद्धाय बालिनं हेममालिनम् ततस्तु वानरामात्यास्तारस्तारापिता प्रभु उवाच वानरो वाक्यम् युद्धप्रेप्सुमुपागतम् राक्षसेन्द्रगतो बाली यस्ते प्रतिबलो भवेत् कोऽन्यः प्रमुखतः स्थातुम् तव शक्तः प्लवङ्गमः चतुर्भ्योऽपि समुद्रेभ्यः सन्ध्यामन्वास्य रावण इदं मुहूर्तमायाति बाली तिष्ठ मुहूर्तकम् एतानस्थिचयान् पश्य य एते शङ्खपाण्डुराः युद्धार्थिनामिमे राजन् वानराधिपतेजसा यद्वा मृतरसः पीतस्त्वया रावण राक्षस तदा बालिनमासाद्य तदन्तं तव जीवितम् पश्येदानीं जगच्चित्रमिमं विश्रवसः सुत इदं मुहूर्तं तिष्ठस्व दुर्लभं ते भविष्यति अथवा त्वरसे मर्तुं गच्छ दक्षिणसागरम् बालिनं द्रक्ष्यसे तत्र भूमिष्ठमिव पावकम् सतुतारं विनिर्भर्त्स्य रावणो लोकरावणः पुष्पकं तत्समारुह्य प्रययौ दक्षिणार्णवम् तत्र हेमगिरिप्रख्यं तरुणार्कनिवाननम् रावणो बालिनं दृष्ट्वा सन्ध्योपासन तत्परम् पुष्पकादवरुह्याथ रावणोऽञ्जनसन्निभः ग्रहीतुं बालिनं तूर्णं निःशब्दपदमब्रजत् यदृच्छया तदा दृष्टो बालिनापि स रावणः पापाभिप्रायकं दृष्ट्वा चकार न तु सम्भ्रमम् शशमालक्ष्य सिंहो वा पन्नगं गरुडो यदा न चिन्तयति तं बाली रावणं पापनिश्चयम् जिद्रिक्षमाणमायान्तं रावणं पापचेतसम् कक्षावलम्बिनं कृत्वा गमिष्ये त्रीन्महार्णवान् दृक्ष्यन्तरिं ममाङ्कस्थं श्रंसदूरुकराम्बरम् लम्बमानं दशग्रीवं गरुडस्येव पन्नगम् इत्येवं मतिमास्थाय बाली मौनमुपास्थितः जपन् वै नैगमान् मन्त्रांस्तस्थौ पर्वतराडिव तावन्योन्यं जिधृक्षन्तौ हरिराक्षसपार्थिवौ प्रयत्नवन्तौ तत्कर्म ईहतुर्बलदर्पितौ हस्तग्राहं तु तं मत्वा पादशब्देन रावणम् पराङ्मुखोऽपि जग्राह बाली सर्पमिवाण्डजः गृहीतु कामं तं गृह्य रक्षसामीश्वरं हरि खमुत्पपात वेगेन कृत्वा कक्षावलम्बिनम् तं च पीडयमानं तु वितुदन्तं नखैर्मुहुः जहार रावणं बाली पवनस्तोयदं यथा अथ ते राक्षसामात्या ह्रियमाणे दशानने मुमोक्ष इषवो बालिं रवमाणा अभिद्रुताः
अन्वीयमानस्तैर्वाली भ्राजतेऽम्बरमध्यगः अन्वीयमानो मेघौघैरम्बरस्थ इमांशुमान् ते शक्नुवन्तः सम्प्राप्तुम् बालिनम् राक्षसोत्तमाः तस्य बाहुरुवेगेन परिश्रान्ता व्यवस्थिताः बालिमार्गादपाक्रामन् पर्वतेन्द्रापि गच्छतः किं पुनर्जीवनप्रेप्सुर्बिभ्रद्वै मांसशोणितम् अपक्षिगणसम्पातान् वानरेन्द्रो महाजवः क्रमशः सागरान् सर्वान् सन्ध्याकालमवन्दत सम्पूज्यमानो यातस्तु खचरैः खचरोत्तमः पश्चिमं सागरं बाली आजगाम स रावणः तस्मिन् सन्ध्यामुपासित्वा स्नात्वा जप्त्वा वानरः उत्तरं सागरं प्रयात् बहमानो दशाननम् बहुयोजनसाहस्रं बहमानो महाहरिः वायुवच्च मनोवच्च जगाम सह शत्रुणा उत्तरे सागरे सन्ध्या मुपासित्वा दशाननम् बहमानो गमद्बाली पूर्वं वै सौमहोदधिम् तत्रापि सन्ध्यामन्वास्य वासविः स हरीश्वर किष्किन्धामभितो गृह्य रावणम् पुनरागमत् चतुर्ष्वपि समुद्रेषु सन्ध्यामन्वास्य वानरः रावणोद्वहनश्रान्तः किष्किन्धोपवने पतत् रावणं तु मुमोचाथ स्वकक्षात् कपिसत्तमः कुतस्त्वमिति चोवाच प्रहसन् रावणं मुहुः विस्मयन्तु महद्गत्वा श्रमलोलनिरीक्षणः राक्षसेन्द्रो हरीन्द्रं तम् इदं वचनमब्रवीत् वानरेन्द्र महेन्द्राभ राक्षसेन्द्रोऽस्मि रावणः युद्धेऽप्सुरिह सम्प्राप्तः स चाद्यासादितस्त्वया अहो बलमहो वीर्य महो गाम्भीर्यमेव च येनाहं पशुवद्गृह्य भ्रामितश्चतुरोर्णवान् एवमश्रान्तवद्वीर शीघ्रमेव च वानर मां चैवोद्वहमानस्तु कोऽन्यो वीरो भविष्यति त्रयाणामेव भूतानां गतिरेषा प्लवङ्गमा मनोनिल सुपर्णानां तव चात्र न संशयः सोऽहं दृष्टबलस्तुभ्य मिच्छामि हरिपुङ्गव त्वया सह चिरं सख्यं सुस्निग्धं पावकाग्रतः दाराः पुत्राः पुरं राष्ट्रं भोगाच्छादन भोजनं सर्वमेवाविभक्तं नौ भविष्यति हरीश्वर ततः प्रज्वालयित्वाग्निं ताबुभौ हरिराक्षसौ भ्रातृत्वमुपसम्पन्नौ परिष्वज्य परस्परम् अन्योन्यं लम्बितकरौ ततस्तौ हरिराक्षसौ किष्किन्धां विशतुर्हृष्टौ सिंहौ गिरिगुहामिव स तत्र मासमुषितः सुग्रीव इव रावणः अमात्यैरागतैर्नीतस्त्रैलोक्योत्सादनार्थिभिः एवमेतत्पुरा वृत्तं बालिना रावणः प्रभो
दर्शितश्चामृतश्चापि भ्राता पावकसन्निधौ बलमप्रतिमं राम बालिनो भवदुत्तमम् सोऽपि त्वया विनिर्दग्धः शलभो बह्निना यथा। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 34 सर्गः। अथ 35 सर्गः। अपृच्छत तदा रामो दक्षिणासाश्रयं मुनिम् प्राञ्जलिर्विनयोपेत इदमाह वचोऽर्थवत् अतुलं बलमेतद्वै बालिनो रावणस्य च न त्वेताभ्यां हनुमता समं त्विति मतिर्मम शौर्यं दाक्ष्यं बलं धैर्यं प्राज्ञता नयसाधनं विक्रमश्च प्रभावश्च हनुमति कृतालयाः दृष्ट्वैव सागरं वीक्ष्य सीदन्तीं कपिवाहिनीं समाश्वास्य महाबाहुर्योजनानां शतं प्लुतः दर्शयित्वा पुरीं लङ्कां रावणान्तःपुरं तदा दृष्टा सम्भाषिता चापि सीता याश्वासिता तथा सेनाग्रगा मन्त्रिसुताः किङ्करा रावणात्मजः एते हनुमता तत्र एकेन विनिपातिताः भूयो बन्धात् विमुक्तेन भाषयित्वा दशाननं लङ्का भस्मीकृता येन पावकेनेव मेदिनी न कालस्य न शक्रस्य न विष्णोर्वित्तपस्य च कर्माणि तानि श्रूयन्ते यानि युद्धे हनुमतः एतस्य बाहुवीर्येण लङ्का सीता च लक्ष्मणः प्राप्ता मया जयश्चैव राज्यं मित्राणि बान्धवाः हनुमान् यदि मे न स्यात् वानराधिपतेः सखा प्रवृत्तिमपि को वेत्तुं जानक्याः शक्तिमान् भवेत् किमर्थं बाली चैतेन सुग्रीव प्रियकाम्यया तदा वैरे समुत्पन्ने न दग्धौ विरुधो यथा न हि वेदितवान् मन्ये हनुमानात्मनो बलम् यदृष्टवान् जीवितेष्टं क्लिश्यन्तं वानराधिपम् एतन्मे भगवन् सर्वं हनुमति महामुने विस्तरेण यथा तत्त्वं कथयामरपूजितो राघवस्य वच श्रुत्वा हेतुयुक्तो मृषिस्ततः हनुमतः समक्षं तोमिदं वचनमब्रवीत् सत्यमेतत् रघुश्रेष्ठ यद्ब्रवीषि हनुमति न बले विद्यते तुल्यो न गतौ न मतौ परः अमोघशापैः शापस्तु दत्तोऽस्य मुनिभिः पुरा न वेत्ता हि बलं सर्वं बली सन्नरिमर्दनः बाल्येऽप्येतेन यत्कर्म कृतं राम महाबल तन्न वर्णयितुं शक्य मिति बाल्यतयास्यते यदि वास्ति त्वभिप्रायः संश्रोतुं तव राघव समाधाय मतिं राम निशामय वदाम्यहम् सूर्यदत्तवरस्वर्णः
सुमेरुर्नाम पर्वतः यत्र राज्यं प्रशास्त्यस्य केसरी नाम वै पिता तस्य भार्या बभूवेष्टा अंजनेति परिश्रुता जनयामास तस्यां वै वायुरात्मजमुत्तमम् शालिशूकनिभाभासं प्रासूतेमं तदाञ्जना फलान्याहर्तुकामा वै निष्क्रान्ता गहने वरा एष मातुर्वियोगाच्च क्षुधया च भृशार्दितः रुरोध शिशुरत्यर्थं शिशुः शरवणे यथा तदोद्यन्तं विवस्वन्तं जपा पुष्पोत्करोपमं ददर्श फललोभाच्च युत्पपात रविं प्रति बालार्काभिमुखो बालो बालार्क इव मूर्तिमान् गृहीतु कामो बालार्कं प्लवतेऽम्बरमध्यगः एतस्मिन् प्लवमाने तु शिशुभावे हनूमति देवदानवयक्षाणां विस्मयः सुमहानभूत् नाप्येवं वेगवान् वायुर्गरुडो न मनस्तथा यथायं वायुपुत्रस्तु क्रमतेऽम्बरमुत्तमम् यदि तावच्छिशोरस्य ईदृशो गतिविक्रमः यौवनं बलमासाद्य कथं वेगो भविष्यति तमनुप्लवते वायुः प्लवन्तं पुत्रमात्मनः सूर्यदाह भयाद् रक्षन् स्तुषार चय शीतलः बहुयोजनसाहस्रं क्रामन्नेव गतोऽम्बरं पितुर्बलाच्च बाल्याच्च भास्कराभ्यासमागतः शिशुरेष त्वदोषज्ञ इति मत्वा दिवाकरः कार्यं चास्मिन् समायत्त मित्येवं नो ददाहस यमेव दिवसं ह्येष ग्रहीतुं भास्करं प्लुतः तमेव दिवसं राहुर्जिधृक्षति दिवाकरम् अनेन च परामृष्टो राहुः सूर्यरथोपरि अपक्रान्तस्ततस्त्रस्तो राहुश्चन्द्रार्कमर्दनः इन्द्रस्य भवनं गत्वा सरोषः सिंहिकासुतः अब्रवीद् भ्रुकुटिं कृत्वा देवं देवगणैर्भृतम् बुभुक्षापनयं दत्त्वा चन्द्रार्कौ मम वासव किमिदं तत्त्वया दत्त मन्यस्य बलवृत्रहन् अद्याहं पर्वकाले तु जिधृक्षुः सूर्यमागतः अथान्यो राहुरासाद्य जग्राह सहसा रविम् स राहोर्वचनं श्रुत्वा वासवः सम्भ्रमान्वितः उत्पपातासनं हित्वा उद्वहन् काञ्चनीं स्रजम् ततः कैलाशकूटाभं चतुर्दन्तं मदश्रवम् शृङ्गारधारिणं प्रांशुं स्वर्णघण्टाट्टहासिनम् इन्द्रः करीन्द्रमारुह्य राहुं कृत्वा पुरःसरम् प्रायाद्यत्राभवत् सूर्यः सहानेन हनूमता अथातिरभसेनागात् राहुरुत्सृज्य वासवम् अनेन च स वै दृष्टः प्रधावन् शैलकूटवत्
ततः सूर्यं समुत्सृज्य राहुं फलमवेक्ष्य च उत्पपात पुनर्व्योम ग्रहीतुं सिंहिकासुतम् उत्सृज्यार्गमिमं रामं प्रधावन्तं प्लवङ्गमम् अवेक्ष्यैवं परावृत्तो मुखशेषः पराङ्मुखः इन्द्रमाशंशुमानस्तु त्रातारं सिंहिकासुतः इन्द्र इन्द्रेति सन्त्रासान् मुहुर्मुहुरभाषत राहोर्विक्रोशमानस्य प्रागेवालक्षितं स्वरम् श्रुत्वेन्द्रोवाच मा भैषी रहमेनं निषूदये ऐरावतं ततो दृष्ट्वा महत्तदिदमित्यपि फलं तं हस्तिराजानमभिदुद्राव मारुतिः तथास्य धावतो रूप मैरावतजिधृक्षया मुहूर्तमववद्घोर मिन्द्राग्न्योरिव भास्वरम् एवमाधावमानं तु नातिक्रुद्धा शचीपतिः हस्तान्तादतिमुक्तेन कुलिशेनाभ्यताडयत् ततो गिरौ पपातैष इन्द्रवज्राभिताडितः पतमानस्य चैतस्य वामाहनुरभज्यत तस्मिंस्तु पतिते चापि वज्रताडनविह्वले चुक्रोधेन्द्राय पवनः प्रजानामहिताय सः प्रचारं स तु संगृह्य प्रजास्वन्तर्गतः प्रभुः गुहां प्रविष्टः स्वसुतं शिशुमादाय मारुतः बिण्मूत्राशयमावृत्य प्रजानां परमार्तिकृत् रुरोध सर्वभूतानि यथा वर्षाणि वासवः वायुप्रकोपाद्भूतानि निरुच्छ्वासानि सर्वतः सन्धिभिर्भिद्यमानैश्च काष्ठभूतानि जज्ञिरे निस्वाध्यायवषट्कारं निष्क्रियं धर्मवर्जितं वायुप्रकोपात् निरयस्थमिवाभवत् ततः प्रजाः सगन्धर्वाः सदेवासुरमानुषाः प्रजापतिं समाधावन् दुःखिताश्च सुखेच्छया ऊचुः प्राञ्जलयो देवा महोदरनिभोदराः त्वया तु भगवन् सृष्टाः प्रजानाथ चतुर्विधाः त्वया दत्तोऽयमस्माकमायुषः पवनः पतिः सोऽस्मान् प्राणेश्वरो भूत्वा कस्मादेषोऽद्य सत्तमा रुरोध दुःखं जनयन्नन्तःपुर इव स्त्रियः तस्मात् त्वां शरणं प्राप्ता वायुनोपहता वयम् वायुसंरोधजं दुःखमिदं नो नुद दुःखहन् एतत् प्रजानां श्रुत्वा तु प्रजानाथः प्रजापतिः कारणादिति चोक्त्वासौ प्रजाः पुनरभाषत यस्मिंश्च कारणे वायुश्चुक्रोध च रुरोध च प्रजाः शृणुध्वं तत्सर्वं श्रोतव्यं चात्मनः क्षमम् पुत्रस्तस्यामरेशेन इन्द्रेणाद्य निपातितः राहोर्वचनमास्थाय ततः स कुपितो निलः अशरीरः शरीरेषु
वायुश्चरति पालयन् शरीरं हि विना वायुं समतां याति दारुभिः वायुः प्राणः सुखं वायुर्वायुः सर्वमिदं जगत् वायुना सम्परित्यक्तं न सुखं विन्दते जगत् अद्यैव च परित्यक्तं वायुना जगदायुषा अद्यैव ते निरुच्छ्वासाः काष्ठकुड्योपमाः स्थिताः तद्यामस्तत्र यत्रास्ते मारुतो रुक्प्रदोहिनः मा विनाशं गमिष्याम अप्रसाद्यादितेः सुताः ततः प्रजाभिः सहितः प्रजापति सदेव गन्धर्वभुजङ्गगुह्यकैः जगाम तत्रास्यति यत्र मारुतः सुतं सुरेन्द्राभिहतं प्रगृह्य सः ततोर्गवैश्वानरकाञ्चन प्रभं सुतं तदोत्सङ्गगतं सदागतेः चतुर्मुखो वीक्ष्य कृपामथाकरोत् सदेव गन्धर्व ऋषियक्षराक्षसैः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 35 सर्गः। अथ 36 सर्गः। ततः पितामहं दृष्ट्वा अथ 36 सर्गः। ततः पितामहं दृष्ट्वा वायुः पुत्रवधार्दितः शिशुकं तं समादाय उत्तस्थौ धातुरग्रतः चलकुण्डलमौलिश्रक् तपनीय विभूषणः पादयोर्न्यपतद्वायु स्त्रिरूपस्थाय वेधसे तं तु वेदविधातेन लम्बाभरणशोभिना वायुमुत्थाप्य हस्तेन शिशुं तं परिमृष्टवान् स्पृष्टमात्रस्ततः सोऽथ सलीलं पद्मजन्मना जलसिक्तं यथा सस्यं पुनर्जीवितमाप्तवान् प्राणवन्तमिमं दृष्ट्वा प्राणो गन्धवहो मुदा चचार सर्वभूतेषु सन्निरुद्धं यथा पुरा मरुरोधाद् विनिर्मुक्तास्ताः प्रजा मुदिता भवन् शीतवात विनिर्मुक्ताः पद्मिन्य इव साम्बुजाः ततस्त्रियुग्म स्त्रिककुत् त्रिधामा त्रिदशार्चितः उवाच देवता ब्रह्मा मारुतप्रियकाम्यया भो महेन्द्राग्निवरुणा महेश्वर धनेश्वराः जानतामपि वः सर्वं वक्ष्यामि श्रूयतां हितम् अनेन शिशुना कार्यं कर्तव्यं बहु भविष्यति तद्दध्वं वरान् सर्वे मारुतस्यास्य तुष्टये ततः सहस्रनयनः प्रीतियुक्तः शुभाननः कुशेशयमयीं माला मुत्क्षिप्येदं वचो ब्रवीत् मत्करोत्सृष्टवज्रेण हनुरस्य यथा हतः नाम्ना वै कपिशार्दूलो भविता हनुमानिति अहमस्य प्रदास्यामि परमं वरमद्भुतम् इतः प्रभृति वज्रस्य ममाबध्यो भविष्यति मार्तण्डस्त्वद्ब्रवीत् तत्र
भगवान्स्तिमिरापः तेजसोऽस्य मदीयस्य ददामि शतिकां कलाम् यदा च शस्त्राण्यध्येतुं शक्तिरस्य भविष्यति तदास्य शास्त्रं दास्यामि येन वाग्मी भविष्यति न चास्य भविता कश्चित् सदृशः शास्त्रदर्शने वरुणश्च वरं प्रादान्नास्य मृत्युर्भविष्यति वर्षायुतशतेनापि मत्पाशादुदकादपि यमो दण्डादवध्यत्व मरोगत्वं च दत्तवान् वरं ददामि सन्तुष्ट अविषादं च संयुगे गदेयं मामिकानैनं संयुगेषु वधिष्यति इत्येवं धनदः प्राह तदा ह्येकाक्षि पिङ्गलः मत्तो मदायुधानां च अवध्योऽयं भविष्यति इत्येवं शङ्करेणापि दत्तोऽस्य परमो वरः विश्वकर्मा च दृष्ट्वेमं बालं प्रतिमहारथ शिल्पिनां प्रवरः प्रादाद् वरमस्य महामतिः मत्कृतानि च शस्त्राणि यानि दिव्यानि तानि च तैरवध्यत्वमापन्नाश्चिरजीवी भविष्यति दीर्घायुश्च महात्मा च ब्रह्मा तं प्राब्रवीद्वचः सर्वेषां ब्रह्मदण्डानामवध्यत्वं भविष्यति ततः सुराणां तु वरैर्दृष्ट्वा इहेनमलङ्कृतम् चतुर्मुखस्तुष्टमना वायुमाह जगद्गुरुः अमित्राणां भयकरो मित्राणामभयङ्करः अजेयो भविता पुत्रस्तव मारुतमारुतिः कामरूपः कामचारी कामगः प्लवताम्बरः भवत्यव्याहतगतिः कीर्तिमांश्च भविष्यति रावणोत्सादनार्थानि रामप्रीतिकराणि च रोमहर्षकराण्येव कर्ता कर्माणि संयुगे एवमुक्त्वा तमामन्त्र्य मारुतं त्वमरैः सह यथागतं ययुः सर्वे पितामह पुरोगमाः सोऽपि गन्धर्वः पुत्रं प्रगृह्य गृहमानयत् अञ्जनायास्तमाख्याय वरदत्तं विनिर्गतः प्राप्य रामवरानेश वरदानबलान्वितः जवेनात्मनि संस्थेन सोऽसौ पूर्ण इवार्णवः तरसा पूर्यमाणोऽपि तदा वानरपुङ्गवः आश्रमेषु महर्षीणामपराध्यति निर्भयः श्रुग्भाण्डान्यग्निहोत्राणि वल्कलानां च सञ्चयान् भग्नविच्छिन्न विध्वस्तान् संशान्तानां करोत्ययम् एवं विधानि कर्माणि प्रावर्तत महाबलः सर्वेषां ब्रह्मदण्डानाम् अवध्यः शम्भुना कृतः जानन्त ऋषयः सर्वे सहन्ते तस्य शक्तितः तथा केसरिणा त्वेष वायुना सोऽञ्जनीसुतः प्रतिषिद्धोऽपि मर्यादां लङ्घयत्येव वानरः ततो महर्षयः क्रुद्धा भृग्वङ्गिरसवंशजाः शेपुरेनं रघुश्रेष्ठ नातिक्रुद्धातिमन्यवः बाधसे यत्समाश्रित्य
बलमस्मान् प्लवङ्गमा तद्दीर्घकालं वेत्तासि नास्माकं शापमोहितः यदा ते स्मार्यते कीर्तिस्तदा ते वर्धते बलम् ततस्तु हृततेजौजा महर्षिवचनौजसा एषोश्रमाणि तान्येव मृदुभावं गतोचरत् अतर्क्ष रजसो नाम बालिसुग्रीवयोः पिता सर्ववानरराजासीत् तेजसा इव भास्करः स तु राज्यं चिरं कृत्वा वानराणां महेश्वरः ततस्त्वर्क्षरजा नाम कालधर्मेण योजितः तस्मिन्नस्तमिते चाथ मन्त्रिभिर्मन्त्रकोविदैः पित्र्ये पदे कृतो बाली सुग्रीवो बालिनः पदे सुग्रीवेण समं त्वस्य अद्वैधं छिद्रवर्जितम् आबाल्यं सख्यमभवत् अनिलस्याग्निना यथा एष शापवशादेव न वेद बलमात्मनः बालिसुग्रीवयोर्वैरम् यदा रामसमुत्थितम् न ह्येष रामसुग्रीवो भ्राम्यमाणोऽपि बालिना देवजानाति न ह्येष बलमात्मनि मारुतिः ऋषिशापाहृतबल स्तदैव कपिसत्तमः सिंहः कुञ्जररुद्धो वा आस्थितः सहितो रणे पराक्रमोत्साहमतिप्रताप सौशील्यमाधुर्यनयानयैश्च गाम्भीर्यचातुर्य सुवीर्यधैर्यैर्हनूमतः कोऽप्यधिकोऽस्ति लोके असौ पुनर्व्याकरणं ग्रहीष्यन् सूर्योन्मुखः प्रष्टुमना कपीन्द्रः उद्यद्गिरेरस्तगिरिं जगाम ग्रन्थं महद्धारयन प्रमेयः ससूत्रवृत्त्यर्थपदं महार्थं ससंग्रहं सिद्ध्यति वै कपीन्द्रः नह्यस्य कश्चित् सदृशोऽस्ति शास्त्रे वैशारदे छन्दगतौ तथैव सर्वासु विद्यासु तपोविधाने प्रस्पर्धतेऽयं हि गुरुं सुराणाम् सोऽयं नवव्याकरणार्थवेत्ता ब्रह्मा भविष्यत्यपि ते प्रसादात् प्रविविवक्षोरिव सागरस्य लोकान्दिधक्षोरिव पावकस्य लोकक्षयेष्वेव यथान्तकस्य हनूमतः स्थास्यति कः पुरस्तात् एषेव चान्ये च महाकपीन्द्राः सुग्रीवमैन्दद्विविधाः सनीलाः सतारतारेयनलाः सरम्भा स्त्वत्कारणाद् रामसुरैर्हि सृष्टाः गजो गवाक्षो गवयः सुदंष्ट्रो मैन्दः प्रभोज्योतिमुखो नलश्च एते च रिक्षाः सह वानरेन्द्रैः स्त्वत्कारणाद् रामसुरैर्हि सृष्टाः तदेतत् कथितं सर्वं यन्मां त्वं परिपृच्छसि हनुमतो बालभावे कर्मैतत् कथितं मया
श्रुत्वागस्त्यस्य कथित रामः सौमित्रिरेव च विस्मयं परमं जग्मुर्वानरा राक्षसैः सह अगस्त्यस्त्वब्रवीद् रामं सर्वमेतच्छ्रुतं त्वया दृष्टः सम्भाषितश्चाधि राम गच्छामहे वयम् श्रुत्वैतद् राघवो वाक्यमगस्त्यस्योग्रतेजसः प्राञ्जलिः प्रणतश्चापि महर्षिमिदमब्रवीत् अद्य मे देवतास्तुष्टाः पितरः प्रपितामहाः युष्माकं दर्शनादेव नित्यं तुष्टाः स बान्धवाः विज्ञाप्यं तु ममैतद्धि यद्वदाम्यागतस्पृह तद्भवद्भिर्मम कृते कर्तव्यमनुकम्पया पौरजानपदान् स्थाप्य स्वकार्येष्वहमागतः क्रतूनहं करिष्यामि प्रभावात् भवतां सताम् सदस्या मम यज्ञेषु भवन्तो नित्यमेव तु भविष्यथ महावीर्या ममानुग्रहकाङ्क्षिणः अहं युष्मान् समाश्रित्य तपो निर्धूतकल्मषान् अनुगृहीतः पितृभिर्भविष्यामि सुनिर्वृतः तदा गन्तव्यमनिशं भवद्भिरिह संगतैः अगस्त्याद्यास्तु तच्छ्रुत्वा ऋषयः संशितव्रताः एवमस्त्विति तं प्रोच्य प्रयातुमुपचक्रमुः एवमुक्त्वा गताः सर्वे ऋषयस्ते यथा गतम् राघवश्च तमेवार्थं चिन्तयामास विस्मितः ततोस्तं भास्करे याते विसृज्य नृपवानरान् सन्ध्यामुपास्य विधिवत् तदा नरवरोत्तमः प्रवृत्तायां रजन्यां तु सोऽन्तःपुरचरोऽभवत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 36 सर्गः। अथ 37 सर्गः। अभिषिक्ते तु काकुत्स्थे धर्मेण विदितात्मनि व्यतीता या निशा पूर्वा पौराणां हर्षवर्धिनी तस्यां रजन्यां व्युष्टायां प्रातर्नृपतिबोधकाः बन्दिनः समुपातिष्ठन् सौम्या नृपतिवेश्मनि ते रक्तकण्ठिनः सर्वे किन्नराः इव शिक्षिताः तुष्टुवुर्नृपतिं वीरं यथा वत्सं प्रहर्षिणः वीरसौम्य प्रबुध्यस्व कौशल्या प्रीतिवर्धन जगद्धि सर्वं स्वपिति त्वयि सुप्ते नराधिप विक्रमस्ते यथा विष्णो रूपं चैवाश्विनोरिव बुद्ध्या बृहस्पतेस्तुल्यः प्रजापति समोह्यसि क्षमा ते पृथिवी तुल्या तेजसा भास्करोपमा वेगस्ते वायुना तुल्यो गाम्भीर्यमुदधेरिव अप्रकम्प्यो यथा स्थाणुश्चन्द्रे सौम्यत्वमीदृशम् नेदृशाः पार्थिवाः पूर्वं भवितारो नराधिप यथा त्वमसि दुर्धर्षो धर्मनित्यः प्रजाहितः न त्वां जहाति कीर्तिश्च
लक्ष्मीश्च पुरुषर्षभ श्रीश्च धर्मश्च काकुत्स्थ त्वयि नित्यं प्रतिष्ठितौ एताश्चान्याश्च मधुरा बन्धिभिः परिकीर्तिताः सूताश्च संस्तवैर्दिव्यैर्बोधयन्ति स्म राघवम् स्तुतिभिः स्तूयमानाभिः प्रत्यबुध्यत राघवः स तद्विहाय शयनम् पाण्डुराच्छादनास्त्रितम् उत्तस्थौ नागशयनाद् हरिर्नारायणो यथा तमुत्थितम् महात्मानम् प्रौहाः प्राञ्जलयो नराः सलिलम् भाजनैः शुभ्रैरुपतस्थुः सहस्रशः कृतोदकः शुचिर्भूत्वा काले हुतहुताशनः देवागारं जगामाशु पुण्यमिक्ष्वाकुसेवितम् तत्र देवान् पितॄन् विप्रान् अर्चयित्वा यथाविधि बाह्यकक्षान्तरं रामो निर्जगाम जनैर्वृतः उपतस्थुर्महात्मानो मन्त्रिणः सपुरोहिताः वसिष्ठप्रमुखाः सर्वे दीप्यमाना इवाग्नयः क्षत्रियाश्च महात्मानो नानाजनपदेश्वराः रामस्योपाविशन् पार्श्वे शक्रस्येव यथामराः भरतो लक्ष्मणश्चात्र शत्रुघ्नश्च महायशाः उपासाञ्चक्रिरे हृष्टा वेदास्त्रय इवाध्वरम् याताः प्राञ्जलयो भूत्वा किङ्करा मुदितानना मुदिता नाम पार्श्वस्था बहवः समुपाविशन् वानराश्च महावीर्या विंशतिः कामरूपिणा सुग्रीव प्रमुखा राम मुपासन्ते महौजसः विभीषणश्च रक्षोभिर्चतुर्भिः परिवारितः उपासते महात्मानं धनेशमिव गुह्यकः तथा निगमवृद्धाश्च कुलीना ये च मानवाः शिरसा वन्द्यराजान मुपासन्ते विचक्षणाः तथा परिवृतो राजा श्रीमद्भिर्ऋषिभिर्वरैः राजभिश्च महावीर्यैर्वानरैश्च सराक्षसैः यथा देवेश्वरो नित्य ऋषिभिः समुपास्यते अधिकस्तेन रूपेण सहस्राक्षाद् विरोचते तेषां समुपविष्टानां तास्ताः सुमधुराः कथाः कथ्यन्ते धर्मसंयुक्ताः पुराणज्ञैर्महात्मभिः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 37 सर्गः। अथ 38 सर्गः। एवमास्ते महाबाहु रहन्यहनि राघवः प्रशासत् सर्वकार्याणि पौरजानपदेषु च। ततः कतिपयाःसु वैदेहं मिथिलाधिपम् राघवः प्राञ्जलिर्भूत्वा वाक्यमेतदुवाचः। भवान् हि गतिरव्यग्रा भवता पालिता भयम् भवतस्तेजसोऽग्रेण रावणो निहतो मया। इक्ष्वाकूणां च सर्वेषां मैथिलानां च सर्वशः अतुलाः प्रीतयो राजन्
संबंधक पुरोगमाः तद्भवान् स्वपुरं यातु रत्नान्यादाय पार्थिव भरतश्च सहायार्थं पृष्ठतश्चानुयास्यते स तथेति ततः कृत्वा राघवं वाक्यमब्रवीत् प्रीतोऽस्मि भवतो राजन् दर्शनेन नयेन च यान्येतानि तु रत्नानि मदर्थं सञ्चितानि वै दुहित्रोस्तान्यहं राजन् सर्वाण्येव ददामि वै एवमुक्त्वा तु काकुत्स्थं जनको हृष्टमानसः प्रययौ मिथिलां श्रीमांस्तमनुज्ञाय राघवम् ततः प्रयाते जनके केकयं मातुलं प्रभुं राघवः प्राञ्जलिर्भूत्वा विनयाद् वाक्यमब्रवीत् इदं राज्यमहं चैव भरतश्च सलक्ष्मणः आयत्तास्त्वं हि नो राजन् गतिश्च पुरुषर्षभ राजा हि वृद्धः सन्तापं त्वदर्थमुपयास्यते तस्मात् गमनमद्यैव रोचते तव पार्थिव लक्ष्मणेनानुयात्रेण पृष्ठतोऽनुगमिष्यते धनमादाय बहुलं रत्नानि विविधानि च युधाजित्तु तथेत्याह गमनं प्रति राघव रत्नानि च धनं चैव त्वय्येवाक्षय्यमस्त्विति प्रदक्षिणं च राजानं कृत्वा केकयवर्धनः रामेण च कृतः पूर्वमभिवाद्य प्रदक्षिणम् लक्ष्मणेन सहायेन प्रयातः केकयेश्वरः हते सुरे यथा वृत्रे विष्णुना सह वासवः तं विसृज्य ततो रामो भयस्य मकुतो भयं प्रतर्दनं काशीपतिं परिष्वज्येदमब्रवीत् दर्शिता भवता प्रीतिर्दर्शितं सौहृदं परम् उद्योगश्च त्वया राजन् भरतेन कृतः सः तद्भवानद्य काशेय पुरीं वाराणसीं व्रज रमणीयां त्वया गुप्तां सुप्राकारां सुतोरणाम् एतावदुक्त्वा चोत्थाय काकुत्स्थः परमासनात् पर्यश्वजत धर्मात्मा निरन्तरमुरोगतम् विसर्जयामास तदा कौशल्या प्रीतिवर्धनः राघवेण कृतानुज्ञः काशेयो यकुतो भयः वाराणसीं ययौ तूर्णं राघवेण विसर्जितः विसृज्यतं काशीपतिं 300 पृथिवीपतीन् प्रहसन् राघवो वाक्यमुवाच मधुराक्षरम् भवतां प्रीतिरव्यग्रा तेजसा परिरक्षिता धर्मश्च नियतो नित्यं सत्यं च भवतां सदा युष्माकं चानुभावेन तेजसा च महात्मनाम् हतो दुरात्मा दुर्बुद्धि रावणो राक्षसाधमः हेतुमात्रमहं तत्र भवतां तेजसा हतः रावणः सगणो युद्धे सपुत्रामात्यबान्धवः भवन्तश्च समानीता भरतेन महात्मना श्रुत्वा जनकराजस्य काननात्तनयां हृताम् उद्युक्तानां च सर्वेषां पार्थिवानां महात्मनाम् कालोऽप्यतीतः सुमहान्
गमनं रोचयाम्यतः प्रत्यूचुस्तं च राजानो हर्षेण महतावृताः दिष्ट्या त्वं विजयी राम राज्यं चापि प्रतिष्ठितं दिष्ट्या प्रत्याहृता सीता दिष्ट्या शत्रुः पराजितः एष नः परमः काम एषा नः प्रीतिरुत्तमा यत्त्वां विजयिनं राम पश्यामो हतशात्रवम् एतत्त्वय्युपपन्नं च यदस्मास्त्वं प्रशंससे प्रशंसार्ह न जानीमः प्रशंसां वक्तुमीदृशीम् आपृच्छामो गमिष्यामो हृदि स्थो नः सदा भवान् वर्तामहे महाबाहो प्रीत्यात्र महतावृताः भवेच्च ते महाराज प्रीतिरस्मासु नित्यदा बाढमित्येव राजानो हर्षेण परमान्विताः ऊचुः प्राञ्जलयः सर्वे राघवं गमनोत्सुकाः पूजितास्ते च रामेण जग्मुर्देशान् स्वकान् स्वकान् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 38 सर्गः।